हरि ओम नमस्ते लोकमान्यवोकोदैकवे नमः बाहुभ्यामुदते नमः जातेरुदशिवातनोरघोरापापकाशि दयानसन्वासन्तमया गिरिसन्ता विजाकशीः जामिकुं गिरिसन्तास्ते विवृतसवे शिवां गिरिसतां गुरुमालिकुंसि पुलकं जगदा शिवेन वचसात्वा गिरिसाच्चा वदामसि यथा नः सर्वे जगदक्षिकुम्भनासतायवोचदधिवक्ता प्रथमो देव्यो विगता अहिं च सर्वान्यं वयं सर्वाक्षजातुधान्योदराचि परासुभ असोजसंभ्रो अरुणो प्रवरोः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च ॐ तत्सुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्